सजादाध्यरिज्यरः पद्यं भूमि मदापुरः यद्वरुषेण हविषः देवायज्ञमसम्पदः वसन्ताद्यधीराञ्जः ग्रीड्मयन्दरण्डभिः सप्तास्य सम्परिदयः त्रिसन्धसमिदकृताः देवाग्धैरं ब्रुवन् यद्वैवं ब्रह्मणो विद्यात् तस्य देवासन्दसे ह्रीज्यते लक्ष्मीज्यवज्ञो आहाराण्डे भर्वे नक्षत्राणि रामाय अस्मिन्हव्यां इदं मनिषाण मनिषाण सर्वं मनिषाण अक्षय्यारणीमहे गाढं विज्ञपदः दैवे लद्धिरन्धुनः मध्यमानुषेभ्यः ओद्धं दिगादभेडय सन्नान्दोन्दिवने सञ्जरुड्भरे वां दां दृश्यं देहि तेज्ञां याज्ञास्यामः वर्णस्वरः माद्धाफल सामसंधानः यज्जुग्धसेन्द्य सहनायदः सहनां ब्रह्मभग्नः अदादग्धन्निधाः एवमेधामः सहन्निधां याज्ञाध वेद सञ्जीयसेम्प्रजया वसुभिः ब्रह्मभग्नसेनाञ्जेन स्वर्गेण लोकेन यज्जन्दसामृढवो विश्वरूपः सन्धाब्जमृताः सम्भवः समेन्द्रमेधयः अमृतस्य देवधारण भूयस शरीरं हेव दर्शन दिग्वामीयमधुमन्थन कर्णाभ्यां भूरिविष्णुः ब्रह्मण गोदोदिमेरय वेदां श्रुतं मे गोपाय आवादेविदं वाणाः पूर्वाणाजीरमान्वनः वासागो शिवमघवज्य अन्नवनैज सर्वदा दधामेन्द्रियमावः लोमसं वसुभिः सहसा आमायन्द ब्रह्मचारिणः हिमायन्दं ब्रह्मचारिणः स्वाहा यमायन्दं ब्रह्मचारिणः स्वाहा एषा जनेनानि स्वाहा श्रेयाम्बस्य दोषानि स्वाहा समावगं प्रभिदस्वाहेति तस्मेन्न सहस्रसागै निबगागं वयमृजे स्वाहा हरे वं श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीबालसुब्रह्मण्यस्वामिने नमः महागुरुवन्दनालय नमः वीराभिषेकं नमः नन्दीयाभिषेकं नमः विद्याभिषेकं नमः तदनन्तरं मधुवर्गस्नानं नमः मधुमधुमधुवतारा मधुवर्गस्नानानन्तरं पञ्चामृतस्नानं नमः कदलीफलाण्डवनं नमः काश्मीरफलाण्डवनं नमः द्राक्षफलाण्डवनं नमः नारङ्गफलाण्डवनं नमः द्राक्षफलाण्डवनं नमः मादुकफलाण्डवनं नमः नानाफलैः समर्पयामि श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीबालसुब्रह्मण्यस्वामिने नमः महाधर्मञ्जनालय महाभिषेकालयेन तदवारिग्नेन वर्णमां चर्तो इड्डसोडसोपचारपूजां च करिष्ये सहस्रशेरुढा पुरुढः
सहस्राग्न सहस्रपादे सभूमिं दिशरवृम्भ आज्यदिड्डन्दसाङ्गुल पुरुषाय वेदं सर्वा यद्भूतं यद्धभव्य उदामृतस्वेदानः यदन्नेनादिरादि एतावानस्य महिमा अधोऽध्याय गज्ञपूर्णः पादनेह भवान् पुनः ततो विसञ्चक्रामदे सहस्रनानसने अभि तस्मान् विराडजायत विराजो अधिपूर्णः स जातोऽध्यरिज्यत पञ्चां भूमिमतो पुरः यत्पुरुषेण हविषाः देवायज्ञमदन्दत वसन्तस्य धीराञ्जो ग्रीड्मयन्मस्वरण्डभिः सन्तास्य सम्परिदयः त्रिसन्तसमितकृताः देवाज्ञल्लम्भानाः अबद्धं पुरुषं वसुदं यज्ञं वरेहि प्रोग्दन् पुरुषं जातमग्नतः तेन देवाय छन्द साज्यारूढञ्जय तस्मायज्ञ सर्वहुतः रुजसामानि जग्निरे चनुदागाय जग्ने तस्माज्ञाता यत्पुरुषं वदतः कथितान्यकल्पयन् महङ्गिमस्य गौभाः काभोरो